मैं उन मंत्रों का आपके सामने उच्चारण कर रहा हूं, जिन मंत्रों को बार बार आपको नित्य सुनना ही चाहिए। 1 बार, 5 बार, 11 बार, 21 बार, 101 बार, जितना आपको समय मिले, मगर नित्य इसको श्रवण करने से ही अपने आप में सफलता मिल जाती है। ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां सह क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सह क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम। ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां सह क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सह क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते
पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवों सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सक्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां सक्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सक्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतैं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सक्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवों सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सक्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां सक्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सक्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतैं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सक्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं
पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण पूर्ण पूर्ण। हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण पूर्ण पूर्ण। हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै सपूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयां गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै सपूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयां गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम पराः परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतीं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम पराः परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतीं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवौं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवौं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयां गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयां गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परा परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवौ सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां स क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतिं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परा परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवौ सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां स क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतिं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवौं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यत्वां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियमाणा यदां सैर्गां युतवौ सदैवौं सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यत्वां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वतं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै सपूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमायः गमायतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमायतैं गमाय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमाय त्वां सदा सक्रियै गमाय मृत्योर्मां सा गमायां गमायतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परो वतं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै सपूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवोंसां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सा क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमायः गमायतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदा पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमायतैं गमाय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमाय त्वां सदा सक्रियै गमाय मृत्योर्मां सा गमायां गमायतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदां स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परा परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवौ सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां स क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतिं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदा पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम परा परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्र्यै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवौ सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां स क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै स क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृतम् अमृतं स चैतन्यतां गमयतिं गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृतो व्रतं व्रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा स चिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा स चिन्तयां पूर्वदा सतौ सा क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद।
ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम पराः परो वटं वै सदां सचैतन्यो प्रमथमयि पूर्वाः सदौ वै सदं मृत्योर्मां पूर्वाः शतं सहस्रियै सह दिवौ सचैतन्यतां प्रवै स पूर्वाः क्रियो क्रियमाणा यदां सैर्गां युतवौ सदैवों सां पूर्वाः अमृतं सचैतन्यतां स प्राणोः प्राणतमं प्राणश्चैतन्यतां सह क्रियै स पूर्वाः क्रियौ पूर्वतं परं पूर्वदमदं स गमयः गमयतैर्वां प्राणोर्वै प्राणः जीवोत वै सह जीवदां वदां स क्रियै स चैतन्यतां स पूर्वै सह प्रियै स पूर्वदां सदा सदै सह क्रियै स पूर्वश्चैतन्यतां सहौषतां सह दीर्घत्वां पूर्वदा मदाः पूर्वोः शतं सह मृत्योर्माम् अमृतां पूर्वत अमृताम् अमृतं स चैतन्यतां गमयते गमय पूर्वाः सदो मामृतो मृत्योर्मां मृत्योर्मैव त्वां पूर्वाः मृत्योर्मयि मृत्यो रतं रतं मृत्योर्मृतं सप्रतां मृत्योर्माम् अमृतं गमय त्वां सदा ह सक्रियै गमय मृत्योर्मां सा गमय गमयतौ सा अमृत्युर्वै पूर्वदा सचिन्तयन्त्वां सह क्रियै स पूर्वाः सतौ सदा सचिन्तयां पूर्वदा सतौ सह क्रियै कल्याण त्वां पूर्णवद प्राणो इह प्राण त्वां जीवो इह जीव त्वां सदैव सदीर्घो यत्वां सहो सदां पूर्वदां मद। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम पूर्ण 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 हरि ओम।